सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं ध्यानचन्दः नाम वणिक् आसीत्। सः जिज्ञासुः, भगवद्भक्तः च। सः प्रतिदिनं स्नानादिकं समाप्य भगवतः पूजां कृत्वा आपणं गच्छति स्म। मध्याह्नपर्यन्तम् आपणं चालयति स्म। अपराह्नं तु सः ध्यानभगवत्कार्यादिभिः यापयति स्म। कदाचित् नगरस्य महाश्रेष्ठी लक्ष्मीपतिः तं स्वगृहम् आनाय्य तस्य शिरसि एकं शिरस्त्रं निधाय अवदत्, महामूर्खाय दातुम् एतत् शिरस्त्रं कारितं मया। भवान् तु वणिक् सन् अपि धनसम्पादने अनादरं प्रकटयति। भवादृशः मूर्खः अन्यः नास्ति। अतः एतत् शिरस्त्रं मया भवते दत्तम् इति। ध्यानचन्दः प्रतिवचनं किमपि न अवदत्। तस्य व्यवहारः तु यथापूर्वम् अनुवृत्तः। बान्धवादयः अपि तस्य मूर्खतां पुनः पुनः उल्लिखन्तः उपहासन्। अथ कदाचित् लक्ष्मीपतिः अस्वस्थः जातः। अस्वस्थ्यवृद्धिकारणतः तस्य अन्तिमकालः सन्निहितः अपि। तदा तं द्रष्टुं गतः ध्यानचन्दः अपृच्छत्, महोदय, परलोके व्यवस्थां परिकल्पयितुं कोऽपि प्रेषितः ननु भवता इति। किमेतत् पृच्छति भवान् ध्यानचन्दवर्या इति साश्चर्यम् अपृच्छत् लक्ष्मीपतिः। परलोके वासाय उत्तमव्यवस्था खलु अपेक्षते? भवतः सेवार्थं पत्नी पुत्र बान्धवादयः भवता सह आगच्छेयुः एव ननु? ध्यानचन्दः अपृच्छत्। परलोकं प्रति न कोऽपि प्रेषयितुं शक्यः। मया सह कोऽपि आगन्तुमपि न अर्हन्ति। बन्धुबान्धवाः, सम्पत्तिः, वाणिज्यम् इत्यादि किमपि नेतुम् अपि न शक्यम्। एकाकितया एव गन्तव्यं मया। एवं तर्हि एतत् शिरस्त्रं धर्तुं भवान् एव योग्यः इति वदन् ध्यानचन्दः स्वशिरसि स्थितं शिरस्त्रं लक्ष्मीपतेः शिरसि स्थापितवान्। किमेतत् क्रियते मित्र? आश्चर्येण पृष्टवान् लक्ष्मीपतिः। तदा ध्यानचन्दः अवदत्, परलोकं प्रति किमपि नेतुं न शक्यते इति जानता अपि भवता आजीवनं प्रभूतं धनं सम्पादितं, किन्तु इदानीं न धनम् उपकरोति न वा उपकुर्वन्ति। बान्धवपुत्रपत्न्यादयः शाश्वताय किमपि असम्पाद्य भवता अशाश्वतजीवनाय बहु सम्पादितम्। एतत्तु महामूर्खतायै। अतः मत्तः अपि श्रेष्ठः मूर्खः भवानेव। तस्माद् एतत् शिरस्त्रं भवते अर्पितं मया।